येनेन्द्रान्भुवनत्रयस्य विलसत् केयूर्हाराङ्गदान् भास्वन्मौलिमणिप्रभा प्रविसरोत् तुङ्गोत्तमाङ्गान्नतान् स्वेषां पादपयोरुहेषु मुनयस् चक्रुः प्रकामं सदा वन्दे पञ्चतयं तमद्य निगदन् नाचारमभ्यर्चितम् अर्थव्यञ्जनतद्वया विकलता कालोपधा प्रस्रयाः स्वाचार्याद्यनपह्नवो बहुमतिश्चेत्यष्टधा व्याहृतं श्रीमज्जातिकुलेन्दुना भगवता तीर्थस्य कर्त्राञ्जसा ज्ञानाचारमहं त्रिधा प्रणिपता म्युद्धूतये कर्मणां शङ्कादृष्टिविमोहकाङ्क्षणविधि व्यावृत्तिसन्नद्धतां वात्सल्यं विचिकित्सनादुपरतिं धर्मोपबृंहक्रियां शक्त्या शासनदीपनं हितपथात् भ्रष्टस्य संस्थापनं वन्दे दर्शन गोचरं सुचरितं मूर्ध्ना नमन्नादरात् एकान्ते शयनोपवेशनकृतिः संतापनं तानवं संख्यावृत्तिनिबन्धनामनशनं विश्वाणमर्धोदरं त्यागं चेन्द्रियदन्तिनो मदयताः स्वादोरसस्यानिशं षोढाबाह्यमहं स्तुवे शिवगति प्राप्त्यभ्युपायं तपाः स्वाध्यायः शुभकर्मणश्च्युतवतः सम्प्रत्यवस्थापनं ध्यानं व्यापृतिरामया विनिगुरौ वृद्धे च बाले यतौ कायोत्सर्जन सत्क्रिया विनय इत् एवं तपः षड्विधं वन्देभ्यन्तरमन्तरङ्गबलवद् विद्वेषिविद्वंसनं सम्यग्ज्ञानविलोचनस्य दधतः श्रद्धानमर्हन्मते वीर्यस्याविनिगूहनेन तपसि स्वस्य प्रयत्नाद्यतेः या वृत्तिस्तरणीव नौ रविवरा लध्वी भवो दन्वतो वीर्याचारमहं तमूर्जितगुणं वन्दे सतामर्चितं तिस्रः सत्तमगुप्तयस्तनुमनो भाषानिमित्त तोदयाः पञ्चेर्यादिसमाश्रयः समितयः पञ्चव्रतानीत्यपि चारित्रोपहितं त्रयोदशतयं पूर्वं न दृष्टं परै राचारं परमेष्ठिनो जिनपतेर्वीरं नमामो वयम् आचारं सह पञ्चभेदमुदितं तीर्थं परं मङ्गलं निर्ग्रन्थानपि सच्चरित्रमहतो वन्दे समग्रान्यतीन् आत्माधीनसुखोदयामनुपमां लक्ष्मीमविद्वंसिनीम् इच्छन् केवलदर्शनावगमन प्राज्य प्रकाशोज्ज्वलाम् अज्ञानाद्यदवीवृतं नियमिनो वर्तिष्यहं चान्यथा तस्मिन्नर्जितमस्यति प्रतिनवं चैनो निराकुर्वति वृत्ते सप्ततैं निधिं सुतपसा मृद्धिं नयत्यद्भुतम् तन्मिथ्या गुरुदुष्कृतं भवतु मे स्वं निन्दतो निन्दितं संसारव्यसनाहति प्रचलिता नित्योदय
प्रार्थिनः प्रत्यासन्न विमुक्तयः सुमतयः शान्तैन सह प्राणिनः मोक्षस्यैव कृतं विशालमतुलं सोपानमुच्चैस्तरा मारोहन्तु चरित्रमुत्तममिदं जैनेन्द्रमोजस्विनः। इच्छामि भन्ते चारित भत्ति काउ सगो कौ तस् आलोचयुं सम्मणान जोयस्य सम्मत्ताहिठ्यस्य सव्वपहाणस्य निर्वाणमग्गस्य कम्मणिज्जरफलस्य खमाहारस्य पञ्चमहव्ययसम्पन्नस्य तिगुत्तिगुत्तस्य पञ्चसमिधिजुत्तस्य नाणझाणसाहणस्य समया इव पवेशयस्य सम्मचारितस्य निच्चिकालम् अञ्चेमि पूजेमि वन्दामि नमंसामि दुःखखौ कम्मखौ बोहिलाहो सुगैगमनं समाहि मरणं जिनगुण संपत्ति हो मज्जम्।